सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं।
सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासा सुधास्राविणीं तिक्तमप्यप्रयन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं